घोराणे रक्षात्मान तथा भुवन पट्टशूलगदादीनि यानि चास्त्राणि दीप्यते हरपल्लव संकेते धैरस्मान् रक्ष सर्वतः ओम ह्रीं महालक्ष्म्यै नमः ओम ह्रीं महालक्ष्म्यै नमः ओम ह्रीं महालक्ष्म्यै नमः ओम ह्रीं महालक्ष्म्यै नमः ओम ह्रीं त्रिशूलवाच ओम एवं सुता दुर्दिव्यैः कुसुमैः अर्चिता जगतान्धात्रे ओम त्रिशूलवाच देवं तातुरेर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्रे तथा गन्धानुलेपनैः भक्त्या समस्ते त्रिदशैर्दिव्यैर्धूपैर्सुलोकिता प्राह प्रसाद सुखे समस्तान् प्रणतान् सुरान् देवुवाच त्रिदशाः सर्वे यदस्मत्तो विवाञ्छितम् ॐ देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते निर्यम् इहतः शत्रु अस्माकं महिषासुर यदि चापि वरुदेयं त्वयास्माकं महेश्वरी